కళ్యాణోత్సవంలో పాల్గొన్న భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాల్సింది. నేను చెప్పిన విధంగా అందరూ తిరిగి చెప్పవలను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిదగే నిదగేర్తినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే శతాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య, ఇప్పుడు మీ పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య, ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం, ఇప్పుడు మీ కుటుంబ సభ్యుల పేర్లు కోరికలను ప్రార్థనలు స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు.
श्रीविकनसे नमः श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमां अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां भगवतो बलेन भगवतो वीर्येण भगवतस्ते सा भगवतकर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुन्नितां प्राणानागम्याम् अस्यां श्रोतौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं वसुदेव देवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासनः श्रीभूमिनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकाण्ठभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाण वैवाहिकमहोत्सवकर्माङ्गं सद्योङ्कर्माङ्गं रक्षामकर्माङ्गं औपासनाग्नौ आगारकर्माङ्गं माङ्गल्यादकर्माङ्गं प्रधानहोमकर्माङ्गं वादहोमकर्माङ्गं सर्वोपकरणसद्यर्थं मृद्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये आदौ विश्वक्सेनाराधनं करिष्ये अदङ्गं करकाराधनं करिष्ये ओं धाराप्तसमानशेषो सरत्सरित्सपरिपूरितेषु अपोभगनन् प्रतिपादयिष्ये गृणोमि दत्ताकं सुतकं शर्मा इदमापस्यवा श्रुतमा शान्ता शान्तमा शुभा श्रुतमा पूता पूतमा पुण्या पुण्यतमा मेद्या मेदितमा अमृता अमृतरसाः पूता पवित्रेण पूता सूर्यस्य रश्मिः ओं येते शतंवरुणये सहस्रं विज्ञाप्पा शावता पुरुत्रा तेभ्यो निदसदुष्टर्विश्वे देवा अमञ्चतमृतस्य करके पाञ्चभौतिकमवाहयामि जले वरुणमवाहयामि पचे समवाहयामि रक्तामृतमवाहयामि कलस्त्रिमवाहयामि वरुणाग्रमः इदमासनम् वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि यातवनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गणोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेनं दुर्बाहं शङ्खचक्रसमन्वितं जगापतिं शृङ्गकेतं स्वपुष्परदवाहनं वमाग्नेयोगस्मादजामहे विश्वे सदात्तं महितो नशम्भो विराजन्ते सुगुणदत्तां रैषामदेशोपदानामनादिः यामे शस्तां दरितां ददातो पद्माकारमण्डले वंशक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानभैणमवाहयामि तत्पत्नीं सूत्रवतीमवाहयामि वामे जगामवाहयामि विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सपन्याहं वाचयिष्ये वाच्यतां सुपन्याहं करोमि कुरुष्म सुप्रोक्षतम् अस्तो प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनागतो विष्णुर्विचक्रमे प्रजज्ञा सप्तदाभिः इदं विष्णुर्विचक्रमे त्रेधानिदते पदं समोढमस्य वाघुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारकन्ने विष्णोः कर्माणि पश्यतगतो वदानि वस्पसे इन्दस्य गज्जस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुरादतं तद्विप्रासो विपण्यवो जाग्रवाकं वस्सविन्दते विष्णोर्यत्परमं पदं भद्रं कन्नेभिः शृणुगामदेवा भद्रं पश्येमाक्षविहत्राः स्तरैरङ्गैः सष्टवाकं दस्तनोभिर्वशेम देवगितं गदागुः पदमण्डसरतो अन्तिदेवागत्तानश्चक्रजलसं तनूना पुत्रा सौगत्रवतो भवन्ति मानो मद्या प्रेरिता घर्गन्तो अन्तरिक्षमगतर्माता सविता सपुत्रः विश्वे देवादिपञ्चजना मदजनृतं यत्पुण्यं नक्षत्रं तद्गुर्वीतवपिठं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् गुरुवेदकारी स्यात् पुण्याः एव कुरुते प्राणानागम्याम् अस्यां श्रुतो श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यां भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो स्वस्ति न इन्द्रो वृद्रस्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमि स्वस्ति न परस्परं ददातु प्राणानागम्या अस्यां श्रुतो श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यामस्ते भवन्तो अब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो अब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो अब्रवन्तो कर्मणे स्वस्ति रथ्यास्महव्ये नमसो मसज्ञा मित्रन्देव मतधेगन्नो अस्तु अनुराधा नविषा वर्तगन्तः तदञ्जीवं सर्वतस्वीराः
प्राणानागम्य अस्यां श्रोतौ श्रीनिवासस्तवनः वैवाहमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मर्जितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपो विष्टां यापवस्थानभोज्ये साधन आपो जनगताजनः पवमानस्वर्जनः पवित्रनिदर्शनिः यः पोदासपनातमां पणन्तमादेव जनाः पणन्तमनवोदिगां पणन्त विश्व आगमः जतवेद पवित्रपदे पवित्रेण पुनाहिमां शुक्रेण देवतीत्यदे आग्ने कृत्वा कृतो कुम्भृणो यत्ते विवित्तमक्षिषे आग्नेवतमन्तरा ब्रह्मतेन पुनीमहे उपाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुणति देव्याघात् यस्यै भक्तिस्तनुवा वेतवष्टाः तगावतमाद्येषु वयज्ञस्यापदगौरगीना वैश्वणरो सविर्मा पुणातो वाथ प्राणेने शिरोमगोभोः या वा पृथिवीपयसापयोभिः वृतावरी यज्ञगे मा पुनीतां वद्भस्य विदस्त्रिभिः वरजुष्टैर्देवन्नभिः आग्ने दक्षयै पुनाहिमां येन देवा अपुनता येनापो दिव्यङ्गदः तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी नृत्येति विसम्प्रतकंसं सर्वकं सबूतमश्नाति सविदं मातरिष्मणा अवमानीर्यो वद्येति विसम्प्रतकंसं तस्मै सरस्वती दुःखे क्षीरकं सर्पिर्मधोदकम् अवमानी स्वस्यगणी हृदगाही पयस्वती विसम्मृतोर्सः ब्राह्मणे शमुदकं विदं पवमानीर्दिशन्तनः इवं लोकमदो अमं कामान् समर्थयन्तनः देवे देवैः समावृताः पवमानी स्वस्यगणी हृदगाही कृतस्तः विसम्मृतोर्सः ब्राह्मणे शमुदकं विदं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यपुणन्तु मां प्राजापत्यं पवित्रं ततोऽद्यामुखं विरण्मयं तेन ब्रह्मविदोमयं भूतं ब्रह्म पुनीमहे इन्द्रस्व नीतिः सगमा पुनातो सोमस्वस्यावृणः समीक्ष्य यमो राजा प्रवणाभिप्रातमां चतुर्वेदामोज्जगन्त्या पुनातो तच्छम्योरावृणीमहे गातुं विज्ञागा गातुं विज्ञपदगे दैवी स्वस्तिरस्त्रः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजं षण्णो अस्तुद्यपदे पंचदुष्पदे ओम शांति शांति शांति। प्राच्यां दिवार्त्वजो मार्जगन्तां दक्षिणागां दिशमाशां पितरो मार्जगन्तां प्रतीच्यां दिशि गृहा पशवो मार्जगन्तामदीच्यां दिस्या पोषतगो वनस्पतगो मार्जगन्तामूर्ध्वागां यज्ञः संवत्सरो यज्ञपधर्मार्जगन्ताम् अधो धराधरेर्नागेभ्यो मार्जगन्ताम् अणोरणीयान् महतो महीयानात्मा गुहायां निहितो सजन्तोः तमक्रतं पश्यति वीतशोको धातुप्रसादात् नहिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताचिदः समिदः सप्त जिह्वा सप्त इमे लोका येषु चरन्ति प्राणा गुहासखां निहिताः सप्त सप्त अतः समुद्रा गृहश्च सर्वेऽस्मान् चिन्तन्ते चिन्तवः सर्वरूपाः अतश्च विश्वावोषधगौरसाश्च येनैष भूतस्तुष्टत्यन्तरात्मा ब्रह्मा देवानां पदवीकवीनां षड्विप्राणां मगिषो मृगाणां सेनाकृध्रानागस्वैधर्वनानागं स्वपवित्रमर्त्यैतिरेभन्ने पुरुणाकर्मः विष्टक्सेनाकर्मः पुनःपाद्यं पुनरर्घ्यं पुनराचरणीयं समर्पयामि यदा सुखं यथास्थनं प्रतिष्ठापयामि सुमनार्थं क्षेमाय पुनरागमनाय च।
वैवाहिकमहोत्सवकर्माङ्गं रक्षाबन्धनपूजां च करिष्ये ओम षण्णोदत्तां नृपदोधिघट्टां स्वयंवरग्रे मृतगे मृतागां ओम षडमवाहयामि सहस्रषमवाहयामि अनन्तमवाहयामि नगरजमवाहयामि शेषाग्रमहागिरमासनं शेषाग्रमहापाद्यं समर्पयामि यज्ञं समर्पयामि याजमनीयं समर्पयामि शेषाग्रमहापुण्यपुष्पैः पूजयामि शेषाग्रमहागुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो आममेतामस्विना भगस्वस्ति देवेतर नर्मणः स्वस्ति पूषा असुरो दधातनः स्वस्ति ज्ञावा पृथिवीषु चेतना स्वस्तगे वयवब्रवामहे समं वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वगणं वस्तगे स्तग आदित्यासो भवन्तनः विश्वे देवानो अद्यानुस्तगे वैश्वानरो वसुरग्निस्वस्तगे देवा अवन्त्रभुवस्वस्तगे स्तनो रुद्रपात्तं हासः स्वस्तिमित्रा वरुणास्तिपद्ये रेवती स्वस्ति नगीन्द्रश्चाग्निशस्त्रोदिते कृते स्वस्ति बन्धा मनुसरेम सूर्यचन्द्रमसा विवा पुनर्दताग्नता जानता सङ्गमे महि स्वस्तगनं तार्क्षमंष्णैव महद्भूतं वागसं देवतानाम् असुरग्नमिन्दसकं समत्सो बृहद्यसोणावमिवारुहेम अं होमुच माङ्गीरसङ्गयं च स्वस्न्यात्रयं मनसा जतार्क्षं प्रयतमानुशरणं प्रपद्ये श्रुतसम्भादे शमगन्नो अस्तु शुभगं शुभम् वृषेन्द्रपुरगेतुनश्वस्तिना अभयङ्करः विष्णवे नमः रक्षाबन्धनं करोमि
मेदिनी देवी वसुन्धरा स्यात् सुधा देवी भासवी ब्रह्मवट्टसपुत्रनागं श्रोत्रं विष्णुर्मणः भूदेव्यै नमः रक्षाबन्धनं करोमि विष्णुस्वां रक्षतु चक्रमूर्तं धनः पूर्वकं सक्तरदक्षिणम् अपरं गदोदीचेन्नन्दकोदस्तात् वासुके रन्तरेषुतरे स्त्राः विज्ञाधीशोत्प्रसादादिन्द्रभगात् दुःखाद्यमो वरुणो विक्रमात् कुबेरार्दक्षगात् श्रेः सर्वाभ्यभूनाभ्य सम्यक्षुमनसः सर्वे रक्षन्तु रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तोऽस्तु प्राणानागम्य अस्यां श्रुतौ श्रीनदस्वनः वैवाहिकमहोत्सवकर्माङ्गमुपासनाग्नौ आघारं करिष्ये ॐ ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुग्धैर्वा वृद्धां संशुद्ध आसीर्वा नमत्तो इन्द्रशुद्धो नागहि शुद्धशुद्धाभिरूतिभिः शुद्धोरगिन्विधा आर्गा शुद्धो मध्यः सौम्यः मयि देवा दृढमागजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्याहोतारावशन्तपूर्वेरिष्टास्यामधनुवा सुवीराः उद्दन्यमानमस्य अमेत्यं पाप्मानमजमानः सगन्तो शिवानशन्तु प्रदश्च स्रशन्नो माता पृथिवी तोकसाता तत्सवितर्वरेण्यम्बर्गो देवस्य धीमहि दिगो यो न प्रचोदयात् गतप्रदेको गतयो निलग्नेर्गतैः समिद्धो गतमस्यान्नं गतपृढस्त्वा सरितोपहन्ते कथं पिबन् सिगजायक्षिदेवान् अविधिरमुण्यस्व उदिरमुण्यस्व स्वस्तिरमुण्यस्व देवसवितः प्रसुवा तत्सवितर्वरेण्यम्बर्गो देवस्य धीमहि दिगो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विधीमतस्सरुचो वेन आवह स भूत्न्यापमा अस्य वेष्टाश्च नदश्च वः ॐ ब्रह्माणमवाहयामि प्रजातमवाहयामि हिरण्यकल्पमवाहयामि पितामहमवाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्वन्तमासकं सोमो वीरं कर्मण्यं ददातु साधन्यं विदत्तकं सभैगं प्रदस्रणं योजना तस्मै ॐ सोमवाहयामि यज्ञाङ्गमवाहयामि इन्द्रमवाहयामि चन्द्रमवाहयामि सोमाय नमः इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्ना वरदा भवतु ब्रह्मन् प्रोक्षयिष्यामि समप्रोक्षयिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नाकस्तपुष्टेजमानो वस्तु सप्तऋषीणागं सुकृताम्यत्र लोकस्तत्रैवं विज्ञजमानं च देहि ॐ प्रोक्ष पात्रादातावमादाग पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वागभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः दिवे त्वा अन्तरिक्षागत्वा पृथिव्यै त्वा कोषागत्वा आदित्यव्यञ्जनमसि पूर्णां प्रसन्तास्तुनामि पाठस्थं देवेभ्यः विष्णवे नमः विष्णोस्तूपोऽसि इति प्राच्य दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि विष्णुमवाहयामि महाविष्णुमवाहयामि सदा विष्णुमवाहयामि व्यापिनाडमवाहयामि श्रुतासि घृतासि ध्रुवासि तारुणासि वनस्पत्यो देवेभ्यः छन्दस्व पृथिव्यापो गृहीष्यामि ब्रह्मण्णपप्रणेष्यामि यजमानवाचं यच्च सोमापप्रणेष्यामि यजमानवाचं यच्च प्रणययज्ञं देवतावर्धयत्तन्नाकस्तपुष्टेजमानो वस्तु सप्तऋषीणाकं सुकृतान्मित्रलोकस्तत्रैवं विज्ञजमानं च देहि ॐ प्रणग को व को वो जनक्तो सवो जनक्तो संविशन्तां दृढपात्राणि देवगज्यागी दक्षिणप्रणदो ब्राह्मण तीर्थेन प्रजातमवाहयां ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयां सोममवाहयामि अग्निशोमानवाहयां ब्रह्माणमवाहयामि इन्द्रमवाहयां सोनवाहयां मृतमवाहयामि रुद्राणवाहयामि आवौ उपस्पृश्य श्रीविष्णुमवाहयां बृहस्पतिमवाहयां मित्रमवाहयां मृणमवाहयाम् आदित्यानवाहयामि अश्विनामवाहयामि पूषणमवाहयां कक्षमवाहयामि सोममवाहयामि औपासनज्ञस्वान् देवान् सर्वदेवानवाहयामि आज्यपात्रे ब्रह्मेष्णुरपामि इन्द्राष्णुरपामि मधुभ्योष्णुरपामि वर्भ्योष्णुरपामि रुद्रेभ्योष्णुरपामि आवौ उपस्पृश्य
पश्य श्रीविष्णुपामे बृहस्पतिष्ठुण्डरपामे यताजुष्ठुण्डरपामे वरुणाजुष्ठुण्डरपामे आदित्येभ्योष्ठुण्डरपामे असभ्यान्तुष्ठुण्डरपामे पोष्णेष्ठुण्डरपामे कक्षाजुष्ठुण्डरपामे कक्षे सोमाजुष्ठुण्डरपामे औपासनिज्ञाशुण्डरपामे विश्वेभ्यो देवेभ्यो शुण्डरपामे स्वदेवेभ्यो शुण्डरपामे आज्यं त्रिपदश्रयामे चरं त्रिपदश्रयामे अग्ने ज्योतिरसे समितस्समित स्वाहा अमृतमसि वा ऋणमसि अन्ततकं रक्षो अन्तरिता अरातकः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातकः चित्पदस्थापना तच्चिद्दणवसो सूर्यस्य स्वाहा वाक्पदस्थापना तच्चिद्दणपवित्रेणवसो सूर्यस्य स्वाहा देवस्थासवितापना तच्चिद्दणपवित्रेणवसो सूर्यस्य स्वाहा करसम्पूर्णा वा सविता गृहीत्वा मूलाग्राभ्याङ्गतग्स्पर्शयित्वा अभ्यच्छ अक्षता आद्या सुरभिः इमामे नैष्टका देवस्सन्तो इन्द्राग्रमः अग्नये नमः यमाग्रमः ऋतये नमः वरुणाग्रमः वायुवे नमः कुबेराग्रमः ईशानाग्रमः अग्नये नमः उतमहाग्रमः कुथाश्री नमः कृष्णर्त्रे नमः व्योमाय नमः वैश्वानराय नमः यज्ञपुरुषाग्रमः अविधर्मण्यस्वा मृतिर्मण्यस्वा गौस्तिर्मण्यस्वा देवसवितप्रथमा अगन्तगत्म आत्मादवेदस्तेनेत्य सवर्धस्व चेद्धवर्तगचास्मानपतिगा भसुमुत्सेनान्नाद्येन समेतग स्वाहा वायुव्यादाग्नेगान्तं प्रजापतगे स्वाहा नैत्यादीशानान्तमिन्द्राग स्वाहा अग्नये स्वाहा सोमाग स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतगे स्वाहा ब्रह्मणे स्वाहा इंद्राग स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आपाउपस्पस्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राग स्वाहा वरुणाग स्वाहा आदित्येभ्य स्वाहा सुभ्यां स्वाहा पूष्णे स्वाहा कक्षाग स्वाहा अक्षते सोमाग स्वाहा औपासनेज्ञाग स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्गा चरुं सावित्र्या गृहीत्वा जुक्त्वा व्यागते ज्योति ओं भूस्वाहा ओं भुवस्वाहा ओं शुभस्वाहा ओं बुद्ध्वस्वाहा अवितेरमक्कस्ताम् अवितेरमक्कस्ताम् स्वस्तिरमक्कस्ताम् देवसवितप्रासाभिः प्राणानागम्याम् अस्यां शवतौ श्रीनिवासस्वमनः वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ आघारान्ते स्वरमन्ततन्त्र सवदोषप्रायश्चित्तार्थम् अतो देवदेवविष्णुतिर्घोष्ये उदिरमुन्यस्वा स्वस्तिरमुन्यस्वा देवसवितप्रसुवाम् अतो देवा अवन्तनागतो विष्णुभुजक्रमे पृथिव्या सप्तनाभिस्वाहा कृतं विष्णुभुजक्रमे त्रयधानदते पदं समोढवस्य भागं सुरे स्वाहा त्रीणि पदावचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणधारगन् स्वाहा विष्णो कर्माणि पश्यगतो अवतारिमस्पते इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णो परमं पथकं सदा पश्यन्ति सूर्यः देवचक्षुरागतग् स्वाहा अद्यप्रासो पण्यवो जाग्रवाकं वसवन्दते विष्णोर्गत्परमं पदग् स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवितरमग्रस्ता अनतरमग्रस्ता स्वस्तिरमग्रस्ता देवसवितप्रासाभिः చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి నీ పెండికి సోవాన పాడి
श्रीमदादिनारायणस्य अचिन्त्या प्रणदत्याभ्रयमानस्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानामेकतमे पृथव्यप्ते च वायुराकाशवदहङ्कारं व्यक्ताव्यक्तसप्तावरणेनावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्धभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानाम् अधोभागे महानालागमानस्य पणिराजस्य जडस्य सहस्रपणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जर पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दन्ते शुण्डात्तण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजते इंद्राग्नेयमनिरति वर्णवायुकुबेरगीशानाख्य अष्टलोकपालकपरिपालिते लोका लोकाचलवलयते लवनेक्षुसुरासप्रतिदिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुशक्रोञ्जकसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसुदृक्षवत्पिण्डपादयात्राख्य सप्तकुलपर्वत विराजिते भारत किं पुरुषहरीरावतभद्राश्वकेतुमाल हिरण्यकरणकगुरुवर्षाख्यण वर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकबस्ति पुन्नागन्धर्वसौम्यवर्णभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 विस्तीर्ण भूमण्डले लक्षगोचर विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवंती कुरुक्षेत्रादि संभूमध्यरेखाया पुरदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले सकल देवतासन्निधौ अनेकजन्मसु इकजन्मणि च एतक्षणपर्यन्तं बाल्ययौवन कौमारवार्धकेषु प्रकाशे च आवर्त अनावृत महापातकादि समस्तक्षगार्धं दशपूर्वेषां दशापरेषां मद्वं स्यानां मातृवं स्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्गात कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतिरात्राप्तोर्याम शान्तप्रवाजपेय पुण्डरीक अश्वमेधकृतो पुण्यपरावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्मोक्षफलसिद्ध्यर्थं श्रीविकणो मुनीन्द्रमतानुसारिभिः भृग्वादन्मन्वदुष्टादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण इतिहास प्रतिपाद कन्यादानकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये
अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शनपाञ्चजन्यकौमोदकीनन्दकशार्ङ्गादि दिव्यपञ्चागधरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकासकवच्छास्त्रोक्तमार्गेण आङ्गे स भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य पञ्चव्यूहवेदेन प्रवर्तमानस्य पारतत्त्वविभवव्यूह अन्तर्यामी अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यातिवशात् उत्पत्तिस्थले कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राग आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुट मकुटमनिगण विजृम्भित पादारविन्दस्य अर्चावतार प्रद्युम्नावतारस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवाग भक्तलोकपरिपालनाग किरीटहार केयूर दिव्याभरणभूषिताग श्रीवत्साङ्कितवक्षस्काग दिव्यकौस्तुभालङ्कृताग दिव्यपीताम्बरधराग दिव्यमाल्याशोभिताग प्रपन्नपारिजाताग निजावताराग स्वर्णगरुडवाहनारूढाग अचिन्त्यात्मतनित्ययवरस्वभावलावण्य तेजोरत्नाकराग सकलशाखाध्यागिनो अखिललोकपवित्रगोत्राग स्वर्णनक्षत्रे मकररासौ जाताग श्री श्रीनिवासस्वामी परब्रह्मणे वराग भार्गवच्यवन आप्नुवान औरवेदल पंचानुषय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं प्रातुनां सुरांगना संसेवितपाधारविन्दां श्रीमहाविष्णोः वक्षस्त्रनिवासिनीं आनन्दगुणात्मकां मूलप्रकृतिरूपां उत्तरगुणनक्षत्रे कन्यारासौ जातां प्रगोत्सङ्कल्पधनकां श्रीदेवी नाम्नीमां कन्यां वृणीमहे दास्यामि काश्यपावत्सारणे द्रवत्रगानुषय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सकलसुरांगना संसेवितपाधारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पधनकां भूदेवी नाम्नीमां कन्यां वृणीमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यां विष्णवेतुभ्यं ब्रह्मलोकजगेशगा कन्यां स्वलङ्कृतां सात्वीं श्रीलागसमेधसे प्रगतोऽहं प्रगच्छामि जन्मकामार्थिसिद्धगे विश्वम्भरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तोऽस्तु।
प्रजापतिस्वाभगुं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि प्रजापतिस्वामगुं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणमुहूर्तस्य मुहूर्तोऽस्तु గోవింద గోవింద హరి గోవింద దేవుడొక్కడే మాకు దిక్కుగాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కతలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కతలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గోవింద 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 పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని రచనబడే మా గుట్టు రమణుల చేతబెట్టు గోవింద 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 రచనబడే మా గుట్టు రమణుల చేతబెట్టు అచ్చమై ఇందుకు పరిహరమేదు కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవ్వరును లేరు కతలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గాలిముట చిక్కితిమి కన్న చోటే తొక్కితిమి ఆలించి ఏమిటి వారమయ్యేమో కాని ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నేరణుమన్యతాం ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానావవంతి దీర్ఘాయురస్తు మే పతిరేదంతాం జ్ఞాతయో మమ స్మహా ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నేరణుమన్యతాం
इयन्नार्युपभ्रूतेऽग्नौ लाचानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भुवस्वाहा ओम शिवस्वाहा ओम भूर्भुवस्वस्वाहा अवितरमग्रस्ता अवितरमग्रस्ता सहस्रमग्रस्ता देवसवितप्रासावीः प्राणानागम्यास्यां श्रुवतो श्रीनिवासस्वरः वैवाहिकमहोत्सवन्माङ्गमोपासनाग्नौ रजहोमान्ते सौदोषप्रायश्चित्तार्थं मतो देवादिवैष्णवतिर्होष्के अवितरमन्यस्वा स्वस्तिरमन्यस्वा देवसवितप्रसुमा ओम अतो देवा अवन्तनागतो विष्णुविचक्रमे पृथिव्या सप्तदा विस्वाहा इदं विष्णुविचक्रमे त्रेधानदते पदं समोढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः तो धर्मान् धारयन् स्वाहा विष्णो कर्माणि पश्यति गतो वदानि पुष्पसे इन्दस्य गज्जस्सका स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिवि वचक्षुरागतग् स्वाहा अद्यप्रासो पण्यवो जाग्रवाकं वस्विन्दते विष्णोर्यत्परमं पदग् स्वाहा ओम भूस्वाहा ओम भुवस्वाहा ओम शिवस्वाहा ओम भूर्भुवस्वस्वाहा अवितरमग्रस्ता अवितरमग्रस्ता सहस्रमग्रस्ता देवसवितप्रासावीः प्राणानागम्यास्यां वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ तमसाज्ञातविष्टान्तो होमं करिष्ये अवितरमन्यस्व स्वस्तिरमन्यस्व देवसवितप्रसुवा ओम यस्कणोत्रिजान्महाकरम् अग्नगे स्वाहा अग्नगे एन्नादाग स्वाहा अग्नगेन्नपतगे स्वाहा प्रजापतगे स्वाहा इन्द्राग स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं तदमुष्मै स्वाहा अग्नगे सुष्टकृते स्वाहा वास्तुपते नमो वास्तुपतगे स्वाहा यन्म आत्मनो मिन्दापूतनिस्तत्पुनः जतवेदा विचर्षणि स्वाहा पुनर्निचक्षुरात् पुनरेन्द्रो बृहस्पतिः पुनर्वे असुरां चक्षुरात्मक्षो स्वाहा इष्टेभ्य स्वाहा पुनर्नष्टेभ्य स्वाहा वैशं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्य स्वाहा तनोभ्य स्वाहा हृद्यै स्वाहा समृत्यै स्वाहा सर्वसमृत्यै स्वाहा ओम येदो ओषितिशीमहि स्वाहा धूमैदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि अक्षरमे पाहि स्वाहा सोमस्य धीमहि चित्तमे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिमे पाहि स्वाहा अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदिर्जीर्णग् स्वाहा द्योर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा ओम सप्तते अग्ने समितः सप्तजिह्वा सप्तऋषगः सप्तधाम प्रगानि सप्तहोत्रा आसदसात्वा गसन्ते सप्तगो नीरा प्रणस्व गतेन स्वाहा सुदान विद्वान् नष्टभृतेन पूर्णमागतिञ्जः विमनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्रागजहोमि स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तृप्यन्ताम् अवितरमग्रस्ता अवितरमग्रस्ता सहस्रमग्रस्ता देवसवितप्रासावी दक्षिण उत्तरतो आवाहितान् देवताभ्यो नमः यदा सुखं यथा स्तमदुष्टापयां सुपरार्थं क्षेमाय पुनरागमनागच पूर्णं मे भूया सर्वं मे भूया अक्षतमक्षित्ये जुहोमि राज्यां दक्षिणायां पश्चिमद परिद्योपनगा दक्षिणद परिद्योपनगा उत्तरद परिद्योपनगा पश्चिमतो विष्णु सदनमसि दक्षिणतो विष्णु सदनमसि उत्तरतो विष्णु सदनमसि प्राच्यां विष्णु सदनमसि सर्वान् प्रसमोक्ष्य गन्धिं विसृज्य अद्भिप्रोक्ष्य आप्यागन्ताम् इति जुहोति आप्यागन्तामापपोषति गोमर्तां प्रसतगच्छतिवं गच्छतो नो वृष्टिमेरगस्वाहा सुद्यन्तां देवसदनकं सुद्यन्तां
देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घायुत्वागा फलागा सतागा सतं च वर्चसे त्रगाकुशम् भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घागत्वागा फलागा दतागा तदं च वर्तसे त्रगाकुशम् आपोहकृष्णामगापुवस्तानभूध्ये धातना महेरणाय दक्षसे योवस्वतमो वस्तुस्य वाचकते घनः कृतिरिव मातरः तस्मा अरङ्गमावभोग्यस्य क्षगागहिन्वता आपो जनगताजनः यत्ते अग्ने तेजस्ते नाहं तेजस्वी भूया संयत्ते अग्ने वर्चस्ते नाहं वर्चस्वी भूया संयत्ते अग्ने हरस्ते नाहं हरस्वी भूया मगे प्रजां मगेन्द्रेन्द्रियं ददातु मगे मेधां मगे प्रजां मगे सूर्यो ब्राधो ददातु मंत्रहीनं क्रियाहीनं भक्तिहीनं हुतासनां यत्कृतमयादिपरिपूर्णं तदस्ते प्रायश्चित्तनेशानि होमकर्मात्मकानि वै यानि तेषामशेषेण कृष्णानुस्मरणं परं नागेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वावात् कौरोमि यद्यत् सकलं परस्मै नारायणागे समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि यथासकं यथास्त्रष्टाभयां समरात्मं क्षेमाय पुनरागमनाय च अग्नये नमः गुडोपहारं समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आदित्योपगच्छ तत्सब्रह्मार्पणमस्तु सर्वं श्री श्री भूमनीला समेत श्री श्रीनिवासार्पणमस्तु।